भविष्यपुराणम् उत्तरपर्व द्विसप्ततितमोऽध्यायः। भीष्मपञ्चकव्रत माहात्म्यवर्णनम्। युधिष्ठिर उवाच यदेतत् अतुलं पुण्यं व्रतानामुत्तमं व्रतं कर्तव्यं कार्तिके मासी प्रयत्नात् भीष्मपञ्चकम्। विधानं कीदृशं तस्य फलं च यदोसत्तमा कथयस्व प्रसादान्मे मुनीनां हितमिच्छताम्। श्रीकृष्ण उवाच प्रवक्ष्यामि व्रतं पुण्यं व्रतानामुत्तमं व्रतं यथा विधि च कर्तव्यं फलं चास्य यथोदितम्। मयापि भृगवे प्रोक्तं भृगुश्चोषणसे ददा उशनापि विप्रेभ्यः प्रह्लादाय च धीमते। तेजस्विनां यथा वह्निः पवनशीघ्रगामिनां विप्रो यथा च पूज्यानां दानानां काञ्चनं यथा भूलोक सर्वलोकानां तीर्थानां जाह्नवी यथा यथाश्वमेधो यज्ञानां मथुरा मुक्तिकाङ्क्षिणां वेदो यथैव शास्त्राणां देवानामच्युतो यथा तथा सर्वव्रतानां तु वरोक्तं भीष्मपञ्चकम्। दुष्करं भीष्ममित्याहुर्न शक्यं तदिहोच्यते यस्तत्करोति राजेन्द्र तेन सर्वं कृतं भवेत्। वसिष्ठभृगो भर्गाद्यैश्चीर्णं कृतयुगादिषु नाभागाङ्गाम्बरीषाद्यैश्चीर्णं त्रेतायुगादिषु शीरभद्रादिभिर्वैश्यैः शूद्रैरन्यैः कलौ युगे दिनानि पञ्च पूज्यानि चीर्णमेतन्महाव्रतम्। ब्राह्मणैर्ब्रह्मचर्येण जपहोमक्रियादिभिः क्षत्रियैश्च तथा शक्त्या शौचव्रतपरायणैः पराधी परिहर्तव्यो ब्रह्मचर्येण निष्ठया मद्यं मांसं परित्यज्य मैथुनं पापभाषणम्। शाकाहारपरैश्चैव कृष्णार्चनपरैर्नरैः स्त्रीभिर्वा भर्तृवाक्येन कर्तव्यं सुखवर्धनम्। विधवाभिश्च कर्तव्यं पुत्रपौत्रादि वृद्धये सर्वकामसमृद्ध्यर्थं मोक्षार्थमपि पाण्डव। नित्यं स्नानेन दानेन कार्तिकीयावदेवत प्रातः स्नात्वा विधानेन मध्याह्ने च तथा व्रती। नद्य निर्झरगर्ते वा समालभ्य च गोमयं यवव्रीहितिलैः सम्यक् तर्पयेच्च प्रयत्नतः। देवान् ऋषीन् पितॄंश्चैव ततोऽन्यान् कामचारिणः स्नानं मौनं नरः कृत्वा धौतवासा दृढव्रतः। ततो नो पूजयेद्देवं सर्वपापहरं हरिं स्नापयेच्चाच्युतं भक्त्या मधुक्षीरघृतेन च। तत्रैव पञ्चगव्येन गन्धचन्दनवारेण चन्दनेन सुगन्धेन कुङ्कुमेनाथ केशवम्। कर्पूरोषीरमिश्रेण लेपयेद् गरुडध्वजं
अर्चयेत् रुचिरै पुष्पैर्गन्धधूपसमन्वितैः गोग्गोलं घृतसंयुक्तं दहेत् कृष्णाय भक्तितः दीपकं च दिवारात्रौ दद्यात् पञ्चदिनानि तु नैवेद्यं देवदेवस्य परमान्नं निवेदयेत् ॐ नमो वासुदेवायेति जपेदष्टोत्तरं शतम् जुहोयाच्च घृताक्तांश्च तिलव्रीहिंस्ततो व्रतीं षडक्षरेण मन्त्रेण स्वाहाकारान्वितेन च उपास्य पश्चिमां सन्ध्यां प्रणम्य गरुडध्वजं जपित्वा पूर्ववन्मन्त्रं क्षितिशायी भवेन्नरः सर्वमेतत् विधानं च कार्यं पञ्चदिनेषु हि संविशेत् कम्बले चास्मिन् पदपूर्वं शृणुष्व मे प्रथमेऽह्नि हरे पादौ पूजयेत् कमलैर्नरः द्वितीये बिल्वपत्रेण जानुदेशं समर्चयेत् पूजयेच्च तृतीयेऽह्नि नाभिं भृङ्गरसेन च मध्ये बिल्वजयाभिश्च ततः स्कन्धौ प्रपूजयेत् ततो नो पूजयेच्छीर्षं मालत्य कुसुमैर्नवैः कार्तिक्यां देवदेवस्य भक्त्या तद्गतमानसः अर्चयित्वा हृषीकेशमेकादश्यां समाहितः सम्प्राश्य गोमयं सम्यं मन्त्रवत्समुपावसेत् गोमूत्रं मन्त्रवत् कृत्वा द्वादश्यां प्राशयेद्व्रतीं क्षीरं तत्र त्रयोदश्यां चतुर्दश्यां तथा दधिं सम्प्राश्य कायशुद्ध्यर्थं लङ्घयेत् तच्चतुर्दिनं पञ्चमे तद्दिने स्नात्वा विधिवत् पूज्य केशवम् भोजयेत् ब्राह्मणान् भक्त्या तेभ्यो दद्याच्च दक्षिणां ततोपदेष्टारमपि पूजयेत् वस्त्रभूषणैः ततो नक्तं समश्नीयात् पञ्चगव्य पुरस्सरम् एवं समापयेत् सम्यक् यथोक्तं व्रतमुत्तमम् सर्वपापहरं पुण्यं प्रख्यातं भीष्म पञ्चकं मद्यपो यस्य जेन्मद्यं जन्मनो मरणान्तिकम् तद्भीष्म पञ्चकं त्यक्त्वा प्राप्नोत्यधिकं फलम् ब्रह्मचर्यं नरश्रीत्वा ब्रह्मचर्यं नरश्चीर्त्वा सुघोरं नैष्ठिकं व्रतम् यत्प्राप्नोति महत्पुण्यं तत्कृत्वा भीष्म पञ्चकं गात्राभ्यङ्गं शिरोभ्यङ्गं मधुमांसं च मैथुनम् ब्रह्मलोकमवाप्नोति त्यक्त्वैकं भीष्म पञ्चकं संवत्सरेण यत्पुण्यं कार्तिकेन च यद्भवेत् यत्फलं कार्तिकेनोक्तं भवेत् तद्भीष्म पञ्चके व्रतमेतत्सुरैः सिद्धैः किन्नरैर्नागगुह्यकैः फलं समीहितं प्राप्य कृत्वाभ्यर्च्य जनार्दनं पापस्य प्रतिमा कार्या रौद्रवक्त्रातिभीषणा खड्गहस्तातिविकृता सर्वलोकमयी नृप तिलप्रस्थोपरि स्थाप्य कृष्णवस्त्राभिवेष्टिता करवीर कुसुमापीडा चलत्काञ्चन कुण्डला ब्राह्मणाय प्रदातव्या कृष्णो मे प्रीयतामिति
अन्येषामपि दातव्यं यत्कृत्वा वसो वाञ्छितं कृतकृत्य स्थिरो भूत्वा विरक्तः संयतो भवेत् शान्तचेत्ता निराबाधः परं पदमवाप्नुयात् नीलोत्पलदलश्यामश्चतुर्दंष्ट्रश्चतुर्भुजः अष्टषष्टैकनयनः शङ्कुकर्णो महास्वनः अष्टषष्टैकनयनः शङ्कुकर्णो महास्वनः जटिद्विजिह्वस्तामस्यो मृगराजतनुच्छदः चिन्तनीयो महादेवो यस्य रूपं न विद्यते इदं भीष्मेन कथितं शरत्तल्पगतेन मे तदेव ते समाख्यातं दुष्करं भीष्मपञ्चकं व्रतं च राजशार्दूल प्रवरं भीष्मपञ्चकम् यस्तस्मिन् स्तोषयेद्भक्त्या तस्मै मुक्तिप्रदोच्युतः ब्रह्मचारी गृहस्थो वा वानप्रस्थोऽथवा यतिः प्राप्नोति वैष्णवं स्थानं सत्कृत्वा भीष्मपञ्चकं ब्रह्मः मध्यपस्तेयी गुरुगामी सदाकृति मुच्यते पातकात् सम्यक् कृत्वैकं भीष्मपञ्चकं नास्माद्व्रतात् पुण्यतमं वैष्णवेभ्यो यतो व्रतम् अथास्मिन् स्तोषितो विष्णोर्नृणां मुक्तिप्रदो भवेत् श्रुत्वैतत् पठ्यमानं तो पवित्रं भीष्मपञ्चकम् मुच्यते पातकेभ्यो वा पाठको विष्णुलोकभाक् धन्यं पुण्यं पापहरं युधिष्ठिरमहाव्रतम् यद्भीष्मपञ्चकमिति प्रथितं पृथिव्याम् एकादशी प्रभृति पञ्चदशी निरुद्धम् अन्नस्य भोजननिवृत्तिवशादमुष्मिन् इष्टं फलं दिशति पाण्डव शार्ङ्गधन्वा इष्टं फलं दिशति पाण्डव शार्ङ्गधन्वा इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे भीष्मपञ्चकव्रतवर्णनं नाम 270तमोऽध्यायः।